चंद्रमा के समस्त दोषों को इस मंत्र जाप से शांत किया जा सकता है। 108 चंद्रमा के मंत्र जाप। दधि शंख तुषाराभं क्षीरोदर्णव संभवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। दधि शंख तुषाराभं क्षीरोदर्णव संभवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। दधि शंख तुषाराभं क्षीरोदर्णव संभवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। दधि शंख तुषाराभं क्षीरोदर्णव संभवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। दधि शंख तुषाराभं क्षीरोदर्णव संभवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। दधि शंख तुषाराभं क्षीरोदर्णव संभवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। दधि शंख तुषाराभं क्षीरोदर्णव संभवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। दधि शंख तुषाराभं क्षीरोदर्णव संभवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। दधि शंख तुषाराभं क्षीरोदर्णव संभवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। दधि शंख तुषाराभं क्षीरोदर्णव संभवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। दधि शंख तुषाराभं क्षीरोदर्णव संभवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। दधि शंख तुषाराभं क्षीरोदर्णव संभवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। दधि शंख तुषाराभं क्षीरोदर्णव संभवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। दधि शंख तुषाराभं क्षीरोदर्णव संभवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। दधि शंख तुषाराभं क्षीरोदर्णव संभवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। दधि शंख तुषाराभं क्षीरोदर्णव संभवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। दधि शंख तुषाराभं क्षीरोदर्णव संभवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। दधि शंख तुषाराभं क्षीरोदर्णव संभवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। दधि शंख तुषाराभं क्षीरोदर्णव संभवं नमामि शशिनं सोमं। शम्भोर्मुकुटभूषणम्। दधिशङ्खतुषाराभं क्षीरोदर्णवसम्भवं नमामि शशिनं सोमं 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 शम्भोर्मुकुटभूषणम्।